एकदन्तं भक्तानाम् एकदन्तमुपास्महे। गुरुब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः। गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। वागर्धाविव सम्पृक्तौ वागर्धप्रतिपत्तये जगद्पितरौ वन्दे पार्वती परमेश्वरम्। स्मृतिपुराणानामालयं करुणालयं नमामि भगवत्पादा शङ्करं लोकशङ्करम्। अज्ञानागानतीर्थं विद्यातीर्थं विवेकिनां सर्वेषां सुखदं तीर्थं भारतीतीर्थमाश्रये। विद्याविनयसम्पन्नं वीतरागं विवेकिनां वन्दे वेदान्ततत्त्वज्ञं विदुषेखरभारती। वाग्भूषणं भूषणम् ज्योतिस्तव भानुमानहरिणे रात्रौ प्रदीपादिकं स्यादेवं रविदीपदर्शनविधौ किं ज्योतिराख्याति मे चक्षुस्तस्य निमीलनादिसमये किं वीर्यो दर्शने किं तत्राहमतो भवान् परमकं ज्योतिस्तदस्मि प्रभो। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वामाराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति। तनीयां सम्पांसुं तव चरणपङ्केरुहभवं विरिञ्चि सञ्चिन्वन् विरचयति लोकानविकलम्। वहत्येनं शौरिः कथमपि सहस्रेण शिरसां हरसंक्षुभ्यैनं भजति भसितो दूरनविधिम्। अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यास्तवकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति। त्वदन्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभीच्य विनया। भयात्रातुं दातुं फलमपि च वाञ्छासमधिकं शरण्ये लोकानां तव चरणावेव निपुणौ। हरिस्त्वामाराध्यां प्रणतजन सौभाग्यजननी पुरानारी भूत्वा पुररिपुमपि क्षोभमदयत्। स्मरोऽपि त्वां नत्वा रतिनयनलेहेन वपुषा मुनीनामप्यन्तः प्रभवति मोहाय महताम्। धनुपा
विशिखा वसन्तः सामन्तो मलयमरुदायोधनरतः तदाप्येकः सर्वम् हिमगिरिसुते तामपि कृपाम् अपाङ्गत्वे लब्ध्वा जगदिदमनङ्गो विजयते कनत्काञ्चीदामा करिकलभकुम्भस्तननता परीक्षीणा मध्ये परिणतशरश्चन्द्रवदना धनुर्बाणान् पाशम् सुनिमपि ददाना करतलैः पुरस्तादास्ताम्नः पुरमरितिरावो पुरुषिका सुधा सिन्धोर्मध्ये सुरविटकिमाटी परिवृते मणिदीपे नीपो पवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयाम् भजन्ति स्वाम् धन्याः कलिजन चिदानन्दलहरीम् मणिमूलाधारे कमपि मणिपूरे हुतवहम् स्थितम् स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपथम् सहस्रारे पद्मे सहरहसि पत्या विहरसे सुधाधारासारैः चरणयुगलान्तर्विगलितैः प्रपञ्चम् सिञ्चन्ति पुनरपि रसाम्नाय महसः अवाप्य स्वाम् भूमिम् भुजगनिभमद्युष्टवलयम् स्वमात्मानम् कृत्वा सविशिकुलकुण्डे कुहरिणी चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भो नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशत् वसुदलकलासत्रिवलया तिरेकाभिः सार्धम् तव शरणको नाम परिणतः करीयम् सौन्दर्यम् तुहिनगिरिकन्ये तुलयितुम् कवीन्द्रः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदा लोकौ सुख्यात् अमरललनायान्ति मनसा तपोभिर्दुष्प्रापाम् अपि गिरिशसायुज्य पदवीम् नरम् वर्षीयांसम् नयनविरसम् नर्मसुजडम् तवापाङ्गालोके पतितमनुधावन्ति शतशः जलद्वेणीबन्धा कुचकलशविस्रस्तसिचया हठात्